देवाभ्यो मङ्गलाय तनो हरि मङ्गलं भगवान् शम्भो मङ्गलं रघुवन्तुजा मङ्गलं पार्वतीनाथ सर्वपापहरो हर सर्वमङ्गलमाङ्गल्ये साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। नमः। ॐ केशवाय नमः, ॐ नारायणाय नमः, ॐ माधवाय नमः। हस्तौ प्रक्षाल्यं गोविन्दाय नमो नमः। पापवित्रा पवित्रो वा सर्वावस्थागतो विवाय कुले पुण्डरीकाक्षवायाभ्यन्तराशुचि पुण्डरीकाक्ष पुनातु। पुण्डरीकाक्षापुनातु। पुनातु पुण्डरीकाक्षः। पृथ्वीमन्त्रस्य मेरुप्रतिरुमलं छन्दः पुरमो देवता आसने विनियोगः पृथ्वी त्वया कृता लोका देवी संविधानता पञ्चधारमादेवी। पवित्रं भोजने मध्ये कृष्णसमाकाय कर्मान्तर्गणो महाभैरवाय नमस्तुभ्यं मधुभ्यां कमलाति। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः ब्रह्मा तस्मै श्री गुरवे नमः। श्री गुरुचरणकमलेभ्यो नमः। बोधिपदेवरूपस्थं कर्मदाक्षे यावत् कर्म समाप्ति तावत् भक्तियो भव। दीपनारायणाय नमः। नमस्कारान् समर्पयामि। हस्ते अक्षरपुष्पाणि गृहीत्वा मङ्गलवार् पठित्वा शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति। यतो यतः समीहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं न पशुभ्यः शान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यधराभ्यां नमः। श्रीपुरन्द्राभ्यां नमः। मातापितर कमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। दिश्योतिषाय श्रीमन्महागणाधिपतये नमः। श्वेतं माधवं तुभ्यं दण्डपाणिं च भैरवं वन्दे काशीं द्वारवृन्दाववाणी मणिकणि वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा विनायकं। गुरुं ब्रह्म विष्णु महेश्वरा सरस्वती ब्रह्म्यादौ सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। इदं विष्णुविचक्रमेतेनानिलदेवतां नमो कुन्दुरे स्वाहा। सङ्कल्पः। हरि ओं तदसद हरि ओं तदसद हरि ओं तदसद। ॐ विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। हरि ओं। विष्णु विष्णु विष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य अद्य श्री रामो अहिर्यपराधे विष्णुपदे श्री श्वेतवाराहकल्पे वैवस्वत्मन्वन्तरे अष्टाविंशति तमे युगे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भूर्लोके भरतखण्डे भारतवर्षे आर्य वैतार्क देशान्तर गत अविमुक्त वाराणसी क्षेत्रे महाश्मशाने आनन्दवने गौरीमुखे त्रिकण्टक विराजते भागीरथ्याः पश्चिमादिक भागे उत्तर वाहन्याः षष्टिसंवत्सराणां मध्ये अस्मिन् वर्षे रौद्र नामाब्धि संवत्सरे मार्कण्ड्य उत्तरायणे ग्रीष्मऋतौ महामङ्गलप्रथमासोत्तमे मासे शुभ पुण्य अधिक ज्येष्ठ मासे शुभेः शुक्लपक्षे अद्य चतुर्दश्यां परतः पूर्णिमायां शुभ पुण्य तिथौ वासरो वासरान्वितायां मन्दवासरान्वितायां कश्यप गोत्र उत्पन्नस्य। मणिसाक्षरमहम प्रतिनिधिभूतो मम यजमानस्य कश्यपगोत्र उत्पन्नस्य श्री साईमन इफ्रेमोफ यजमानस्य कृते आयु आरोग्यता नैरुजिता प्राप्त्यर्थं प्रचलित कार्य क्षेत्रे निर्विघ्नता पूर्वक उत्तरोत्तर वृद्ध्यर्थं राज्ये न्यायालये सर्वत्र यश विजय कीर्ति लाभादि प्राप्त्यर्थं अप्राप्त लक्ष्म्याः प्राप्त्यर्थं प्राप्त लक्ष्म्याः चिरकाल संरक्षणार्थं दैहिक दैविक भौतिक त्रिविध ताप शमनार्थं जन्म वर्ष लग्न कुंडल्यां मध्ये सूर्यादि ग्रहजनित सकल अरिष्ट निवारणार्थं शुभता शुभफल प्राप्त्यर्थं जन्म वर्ष लग्न कुंडल्यां मध्ये शनि ग्रह जनित सकल अरिष्ट निवारणार्थं शुभता शुभफल प्राप्त्यर्थं विशेषतः यजमानस्य आकर्षण ग्रहण शक्ति प्राप्त्यर्थम आवश्यकता नियंत्रण शक्ति प्राप्त्यर्थम अभयन शक्ति प्राप्त्यर्थम आत्म निश्चिंतता बल प्राप्त्यर्थम विशेषतः अमेरिका देशे नागरिकता प्राप्ति कामनयः भगवतः श्री शनि देवताः कृपा प्रसाद प्राप्त्यर्थं शनि वैदिक मंत्रस्य यथासंख्याकान् जपम् अहं करिष्ये। पुनः हस्ते जलमादाय तत्रादौ निर्विघ्नता सिद्ध्यर्थं गणपति अंबिका ध्यानम् अहं करिष्ये। जज्जाग्रतो दूरमुदैते जयवन्दनततैवैति दूरङ्गमं ज्योतिरेकान्तन्वे मनः शिवसङ्कल्पमस्तु। संकल्पसिद्धिरस्तु संकल्पसिद्धिरस्तु संकल्पं शुभं भवतु। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम अहं जानि सर्वधर्म त्वं जाति सर्वधर्म। अम्बे अम्बिके अम्बालिके नमानयति कश्चन सर्वः सर्वोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि। माल्यादीनि सुगन्धीनि मङ्गलत्यादीनि प्रभु मया एतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। लम्बोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रम् उद्यद्विभाकरविभोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रियै भद्रायै नियतः प्रणतात्मतां गणेशाम्बिकाभ्यां नमः। प्रार्थनापूर्वकनन्तानन्तकोटि नमस्कारान् समर्पयामि। अनेन पूजनेन महागणपतिदेवताः प्रियन्तान् नमः। नमः सम्भवाय च मयो भवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवधराय च साम्बसदा शिवाय नमः। नमस्कारान् समर्पयामि। शं शनिश्चराय हंसाय नमः। शं शनिश्चराय वरसे स्वाहा। शं शनिश्चराय उषाय वषट। शं शनिश्चराय कवचाय ॐ। शं शनिश्चराय निद्रधराय वषट। शं शनिश्चराय हसाय वषट। सन्नो देवी रवितयामो भवन्तु पीतये संयो रविस्रवन्तु नः। चैत्राय नमः। पार्वती पते हर हर महादेव। संकल्प। ओम आपविद्रा गुरुवा पुंडरीकाक्ष। ओम पृथ्वीतमन्तस्य वीरपुरुषस्य सदाः कुर्मो देवताः पवित्रं कुरुचासनं ऊर्ध्वकेशविरूपाक्षि मांससौणितभोजने तिष्ठते विशिखामध्ये चामुण्डे चापराजते तीक्ष्णमहाकाय कल्पान्नदायनोपमा भैरवाय नमस्तुभ्यं हरियां दातुमनसि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मां जतो जतः समीहसे ततो नो अभयं कुरु सन्ना कुरु प्रजाभ्यो भयन्नः वसुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपते नमः। मङ्गलमूर्ते नमः। संकल्पाः। ॐ तत्सत्। श्री विष्णोर्विष्णोर्विष्णोः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञाः प्रवर्तमानस्य अद्य श्रीब्राह्मणो निद्वितीयप्रार्थे विष्णुपदे श्रीश्वेतवाराह कल्पे वैवस्वत्मन्मन्वन्तरे 28तमे कलयुगे कलिमितं चरणे भूलोके भरतवर्षे भारतखण्डे आद्यावर्तिकदेशान्तर्गतो श्री काशी विश्वनाथ मंदिर परिसन्निधौ श्री त्रिपुरा भैरवी देव्याः मंदिर परिसरे प्रभवादि मध्ये अस्मिन् वर्षे रौद्रनामा श्री सूर्य उत्तरायणे ग्रीष्म महामांगल मासे पूर्ण पवित्र मासे अधिक ज्येष्ठ मासे शुभे शुक्ले पक्षे शुक्ल पक्षीय अद्य औदैक चतुर्दश्यां वर्ताः पूर्णिमायां शुभपुण्यतिथौ सायुग्मतिथौ वासरोऽस्तु मन्दवासरान्वितायां कश्यप गोत्राः साइमन इफ्रेमो इफ्रोमेक मोप यजमानस्य श्रुति स्मृति पुराणोत्तफल प्राप्त्यर्थं सकल ऐश्वर्य मनोरथ कामना सिद्ध्यर्थम जन्म वर्ष लग्न कुण्डल्याम् अंतर्गत अरिष्टादि ग्रह गोचरादि सर्वविध पीडानां जडति शमनार्थम स्वीयादि मनोनिवृत्ता सिद्ध्यर्थं शुभता शुभफल प्राप्त्यर्थम विशेषताः आकर्षण ग्रहण शक्ति प्राप्त्यर्थम आवश्यकता नियंत्रता शक्ति प्राप्त्यर्थम अभेद्य शक्ति प्राप्त्यर्थम आत्म निश्चिंतता बल प्राप्त्यर्थम अमेरिका देशस्य नागरिकता प्राप्त झटति प्राप्त्यर्थम श्री शनि ग्रह जनित दोष उपदोष झटति शमनार्थम श्री शनि ग्रह कृपा प्रसाद प्राप्त्यर्थम सुप्रसन्नार्थे हे श्री शनि वैदिक मंत्रस्य जपम अहं करिष्ये। तत्रादौ निर्विघ्नता पूर्वक आदौ गणपति स्मरणं भैरव स्मरणं सद्गुरु स्मरणं च मां करिष्ये। लम्बोदरं परं सुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रम् उद्यद्दिवाकर्णिवोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपते नमः। वाराणस्यां भैरवो देव संसार भयनाशन अनेक जन्म कृतं पापं स्मरणेन विनश्यति। श्रीमद्भैरवाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सप्त श्री गुरुचरण कमलेभ्यो नमः। क्षेत्राधिपते बम्बटकाय नमः। ॐ सं शनिश्चराय हृदयाय नमः। ॐ सं शनिश्चराय सरसे स्वाहा। ॐ सं शनिश्चराय शिखाय वगट। ॐ सं शनिश्चराय कवचाय। ॐ सं शनिश्चराय नेत्राय वगट। ॐ सं शनिश्चराय अस्त्राय पट। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं शनिश्चरं नमाम्यहम्। ॐ मां सन्नो देवीरविष्ट आपो भवन्तु पीते संयोर्विस्रवन्तु नः। ॐ सं शनिश्चराय नमः। ॐ ऐं ह्रीं अक्षमालिकायै नमः। है।